कुलिशेनाहतस्याशु बहुशुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषारक्तसम्भवाः समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तम् पुरुषास्ततो जाता सहस्रशः गदया ताडयामास गदयाताडयामास ऐन्द्रितमसुरेश्वरम् चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या कौमारी वाराही च तथासिन माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्याः सर्वा ये वाहनत्पृथक् मातृः रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन सङ्ख्यतशोऽसुरा